सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा सरस्वती महाभद्रा महामाया वरप्रदा श्रीप्रदा पद्मनिलया पद्माक्षी पद्मवक्त्रगा शिवानुजा पुस्तकभृत् ज्ञानमुद्रारमापरा कामरूपा महाविद्या महापादकनाशिनी महाश्रया मालिनी च महाभोगा महाभुजा महाभागा महोत्साहा दिव्याङ्गासुरवन्दि महाकाली महापाशा महाकारा महाङ्गुषा पीता च विमला विश्वा विद्वन्माला च वैष्णवी चन्द्रिगा चन्द्रवदना चन्द्रलेखा विभूषिदा सावित्री सुरसा देवी दिव्यालङ्कारभूषिदा वाग्देवी वसुधा तीव्रा महाभद्रा महाबला भोगदा भारीभामा गोविन्दा गोमदी शिवा जडिलाविन्द्यवासा च विन्ध्याचलविराजिता चण्डिका वैष्णवी ब्राह्मी ब्रह्मज्ञानैकसाधना सौदामिनी सुधामूर्ति सुभद्रा सुरपूजिता सुवासिनी सुनासा च विनिद्रा पद्मलोचना विद्यारूपा विशालाक्षी ब्रह्मजाया महाफला त्रयीमूर्ति त्रिकालज्ञा त्रिगुणाशास्त्ररूपिणी शुम्भासुरप्रमथिनी शुभदा जस्वरात्मिका रिक्तबीज निहन्द्रीजा चामुण्डा चाम्बिका तथा मुण्डकायप्रहरणा धूम्रलोचनमर्धना सर्वदेवस्तुदा सौम्या सुरा सुरनमस्कृता कालरात्रि कलाधारा रूपसौभाग्यदायिनी वाग्देवी च वरारोहा वाराही वारिजासना चित्राम्बरा चित्रगन्धा चित्रमाल्यविभूषिदा 간다카맘ప్రదావంద్యవిद्याதர்సుపూచితా쉐దానేనానీలపూజాచతుర్వర్గఫలప్రదాచదురాననసామ్రాజ్యక్తమధ్యనిరంజనహంసாசననీలజఙ్ఘాబ్రహ్మవిష్ణుశివాత్మికాఏవంసరసుదీదేవ్యానామనామస్తోత్రంసదమ్ इति श्रीसरस्वत्यष्टोत्तर सदनामस्तोत्रं सम्पूर्णम्